Sri Sharada Savitri Center of Musical Sciences presents Sri Rama Bhakta Anjaneya Stotramalika, a series of 10 new stotra compositions on Sri Rama Bhakta Hanumanta. We first start the series with prayers to Sri Ganapati and Sri Rama. Stotra composition Sri Sharada Savitri Center of Musical Sciences. Both these stotras are in Shardula Vikriditam Vrittams. These stotras are rendered by Kannan brothers, Chiranjeevi Shreyas Kannan and Chiranjeevi Tejas Kannan. शर्वाणि प्रियनन्दनं शुभकरं शर्वात्मजं शाश्वतम् शर्वाणि प्रियनन्दनं शुभकरं शर्वात्मजं शाश्वतम् प्राज्ञं सौम्यगणेश्वरं गुहगुरुं विघ्नेश्वरं भक्तिदम् प्राज्ञं सौम्यगणेश्वरं गुहगुरुं विघ्नेश्वरं भक्तिदम् गीतातत्त्वविशारदं गणपतिं ज्ञानप्रदं मुक्तिदम् गीतातत्त्वविशारदं गणपतिं ज्ञानप्रदं मुक्तिदम् वन्देऽहं गणनायकं सुखकरं सर्वत्र सिद्धिप्रदम् वन्देऽहं गणनायकं सुखकरं सर्वत्र सिद्धिप्रदम् वन्देऽहं गणनायकं सुखकरं सर्वत्र सिद्धिप्रदम् सर्वाराध्यमभीष्टदं रघुवरं कोदण्डरामं परम् सर्वाराध्यमभीष्टदं रघुवरं कोदण्डरामं परम् सीतावल्लभमीप्सितार्थवरदं सायुज्यभाग्यप्रदम् सीतावल्लभमीप्सितार्थवरदं सायुज्यभाग्यप्रदम् लङ्केशघ्नमनन्यशान्तवदनं वीराञ्जनेयप्रियम् लङ्केशघ्नमनन्यशान्तवदनं वीराञ्जनेयप्रियम् सर्वत्राभयदायकं सममतिं श्रीरामचन्द्रं श्रये सर्वत्राभयदायकं सममतिं श्रीरामचन्द्रं श्रये सर्वत्राभयदायकं सममतिं श्रीरामचन्द्रं श्रये